गत्वादु समहात्मानं रामं सत्यपराक्रमम् आयषत् भ्रातरं रामम् आर्यभावा पुरस्कृतः। ओं श्रीं राम रामाय स्वाहा। रामाय इदं त्वमेन राजा धर्मज्ञ इति रामं वचो ब्रवीत्। रामोऽपि परमोधारः सुमुखः सुमहाशयाः। ओं श्रीं राम रामाय स्वाहा। रामाय इदं नैच्छत् पितुरादेशात् राज्यं रामो महाबलः पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः। ओं श्रीं राम रामाय स्वाहा। रामाय इदं निवर्तयामास ततो भरतं भरताग्रजः सकामामनवाप्यैव रामपादा उपस्पृशन्। ओं श्रीं राम रामाय स्वाहा। रामाय इदं प्रतिज्ञातस्य रामेण वदः संयति रक्षसां ऋषीणाम् अग्निकल्पानां दण्डकारण्यवासिनाम्। ओं श्रीं राम रामाय स्वाहा। रामाय इदं तेन तत्रैव वसता जनस्थाय स्वाहा। रामाय इदं सहायं वरयामास मारीचं नाम राक्षसं वार्यमाना सुबहुषो मारीचेन स रावणः। ओं श्रीं राम रामाय स्वाहा। रामाय इदं न विरोधो बलवता क्षमो रावणतेन ते अनादृत्य तद्वाक्यं रावणः कालचोदितः। ओं श्रीं राम रामाय स्वाहा। ओं श्रीं राम रामाय स्वाहा। रामाय इदं जहार भार्यं रामस्य रुद्रं हत्वा जटायुषं रुद्रं च निहतं दृष्ट्वा हृतं श्रुत्वा च मैथिलीम्। ओं श्रीं राम रामाय स्वाहा। रामाय इदं धर्मचारिणीम्। ओं श्रीं राम रामाय स्वाहा। रामाय इदं श्रमणीं धर्मनिपुणाम् अभिगच्छेति राघवं सोऽभ्यगच्छेन्महातेजः शबरीं शत्रुसूदनः। ओं श्रीं राम रामाय स्वाहा। यथा संकल्पित पूर्वाभाद्र नक्षत्र प्रयुक्त वन्य सूक्त संक्षेप रामायण हवन संपूर्णता सिद्ध्यर्थं सकल देवता तृप्त्यर्थं पूर्णादि होमं करिष्ये इति संकल्प्य ओम एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्ट नव दश एकादश द्वादश ओम सप्तदनग्ने समेत सप्तरिक्वा सप्तरुधर सप्तद प्रजानि सहोत्रा सप्तरात्मा जदन्ति सप्तजानीरा प्रणस्व कृतेन इदं विष्णुर्विक्रमे त्रेधा निदधे पदं समूढमस्य भागं सुरे स्वाहा श्री विष्णवे परमात्मनधिराम् ऊर्धारान् युगोधिपधोर्मे धाराधरिभाधेटाहुजते दृश्यवादेन धारामुष्मिन् लोके बिम्बमानोपदिष्टिराट्येन जुहोत् योवाध्यन्ते धोपधोर्धारादे तथैवात्मैते धोपरुन्धे पामाने वावरुन्धे सम्पादाद्यते जनं कुर्यात् ततः शाला प्रदक्षिणीं कुर्यात् ओम ओम सुगंधलेन संपूर्या वर्मणा परधिज्जा परिषेकावनिष्ठवारिणा दर्शनार्थमागतान् सर्वान् भक्तान् प्रोक्षरेत् नमस्ते देवं किरीटादिविभूषितम् अग्निमण्डलमध्यस्थं ध्यायेत् यज्ञपतिं वरिं ततः अग्निस्थं भगवन्तम् अरिङ्ग्रहाण स्वाहा
गंधमिदं ग्रहाण स्वाहा पुष्पमिदं ग्रहाण स्वाहा धूपमिदं ग्रहाण स्वाहा धूपमिदं ग्रहाण स्वाहा मधुपर्कमिदं ग्रहाण स्वाहा ओम आजाक्यग्ने भूर्भुवस्व स्वाहा तुम देवानां बृहत्तनदहदवेदोदासन सरस्वतेन्वमग्भुस्ताः देवरविदप्रासावी अंदरू కూడా చెప్పండి మంత్రహీనం క్రియాహీనం భక్తిహీనం హుతాసన యత్కృతంతు మయా దేవ పూర్వాభాద్ర నక్షత్ర ప్రయుక్త హోమేన యదర్చితం భగవాన్ అగ్నిస్థ శ్రీమన్నారాయణ ప్రియత ఇత్యక్షరోదకం విసృజేత్ ఆసనాద్యందు క్రియాహీన మంత్రహీనమవక్తికం తత్సర్వం క్షమ్యతాం దేవనార మాత్మసాత్ కురు యజ్ఞేశ్వర సుప్రీతా సుప్రసన్నా వరదా భవతు సాష్టాంగం ప్రణమ్య ప్రవరముచ్చరేత్ నృసింహాయ నమః హయగ్రీవాయ నమః అగ్నిశానకోనయో ఓం స్వాహా तदाह प्रोक्षरी जलमादाय ओम प्राच्यान्निधि वासुदेव दक्षिणायां प्रदेच्चां उदीच्चां ऊर्ध्वायां महापुरुषो माद्धेदात् तदाह ब्रह्माणमुद्वास्य ओम गं ब्रह्मणे नमः यदा स्थानमुद्वासयामि तदाह ओम भज गट्टिमेलु ओम याते निज्ञानस्तरे आत्मात्मानो भुव आजायमानसक्षदरैः शुभ आजायमानसक्षदरैः ओम भूर्भुवस्सुभ आजायमानसक्षदरैः कुण्डभस्मनाकूर्तेनल्लात् धूपशिखाकृतीन् ऊर्ध्वपुण्ड्रान् धारयति अंतरिक्षं शान्तिं दत्त्वाजिना शान्तादं मे शान्ताभिदकं शमयति पृथिवी शान्तिरन्तरिक्षं शान्तिर्द्यौः शान्तिर्दिरः शान्तिर्ब्रह्म ब्राह्मणः शान्तिः शान्तिर्मेऽस्तु शान्तिः ओम शान्तिः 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 साधनं तवैवेदं ग्रहाण पुरुषोत्तम उपचारापदेन कृतानखरहरमजा अपचारानि मान् सर्वाणि क्षमस्व पुरुषोत्तम भूमौ स्खलितपादानां भूमिरेवावलम्बनं त्वयि प्रतिपन्नानां त्वमेव शरणं विभो व्यस्तहस्तप्रणमेत् बोल विघ्नेश्वर भगवान की राजा रामचंद्र भगवान की बोल पवन सुत हनुमान की यज्ञेश्वर भगवान की गोविंदा।